श्री हनुमद्रक्षास्तोत्रम्। प्रणम्य श्री गणेशं च श्रीरामं मारुतिं तथा रक्षामि मां पठेत् प्राज्ञः श्रद्धा भक्ति समन्वितः। शिरो मे हनुमान् पातु भालं पवननन्दनः। आञ्जनेयो दृशो पातु रामचन्द्र प्रियश्रुति। घ्राणं पातु महावीरो मुखं लक्ष्मण प्राणदः। जिह्वां मनोजवः पातु कण्ठं पातु जितेन्द्रियः। स्कन्धो महाबली पातु भुजो सङ्कटमोचनः। करो विशम्भरः पातु हृदयं सर्वशक्तिमान्। मध्यं पातु महातेजः नाभिं सागरलग्नकः। रामदूतं कटी पातु शक्तिनी राक्षसेन्द्रजित्। उरुपुच्छ बलः पातु भीमगर्वापहारकः। जानुनी श्रीपदः पातु जङ्गे लङ्काप्रदाहकः। पादौ श्रीरामभक्तस्य सूर्यमण्डलभक्षकः। हनुमान् पातु मे कायं मकरध्वजन्मदः। एतां रुद्रबलोपेतां रक्ष्याम्यः सुकृती पठेत्। सदीर्घायु सुखी पुत्री बलवान् बुद्धिमान् भवेत्। प्रणम्य श्री गणेशं च श्रीरामं मारुतिं तथा रक्षामि मां पठेत् प्राज्ञः श्रद्धा भक्ति समन्वितः। शिरो मे हनुमान् पातु भालं पवननन्दनः। आञ्जनेयो दृशो पातु रामचन्द्र प्रियश्रुति। घ्राणं पातु महावीरो मुखं लक्ष्मण प्राणदः। जिह्वां मनोजवः पातु कण्ठं पातु जितेन्द्रियः। स्कन्धो महाबली पातु भुजो सङ्कटमोचनः। करो विशम्भरः पातु हृदयं सर्वशक्तिमान्। मध्यं पातु महातेजः नाभिं सागरलग्नकः। रामदूतं कटी पातु शक्तिनी राक्षसेन्द्रजित्। उरुपुच्छ बलः पातु भीमगर्वापहारकः। जानुनी श्रीपदः पातु जङ्गे लङ्काप्रदाहकः। पादौ श्रीरामभक्तस्य सूर्यमण्डलभक्षकः। हनुमान् पातु मे कायं मकरध्वजन्मदः। एतां रुद्रबलोपेतां रक्ष्याम्यः सुकृती पठेत्। सदीर्घायु सुखी पुत्री बलवान् बुद्धिमान् भवेत्। प्रणम्य श्री गणेशं च श्रीरामं मारुतिं तथा रक्षामि मां पठेत् प्राज्ञः श्रद्धा भक्ति समन्वितः। शिरो मे हनुमान् पातु भालं पवननन्दनः। आञ्जनेयो दृशो पातु रामचन्द्र प्रियश्रुति। घ्राणं पातु महावीरो मुखं लक्ष्मण प्राणदः। जिह्वां मनोजवः पातु कण्ठं पातु जितेन्द्रियः। स्कन्धो महाबली पातु भुजो सङ्कटमोचनः। करो विशम्भरः पातु हृदयं सर्वशक्तिमान्। मध्यं पातु महातेजः नाभिं सागरलग्नकः। रामदूतं कटी पातु शक्तिनी राक्षसेन्द्रजित्। उरुपुच्छ बलः पातु भीमगर्वापहारकः। जानुनी श्रीपदः पातु जङ्गे लङ्काप्रदाहकः। पादौ श्रीरामभक्तस्य सूर्यमण्डलभक्षकः। हनुमान् पातु मे कायं मकरध्वजन्मदः। एतां रुद्रबलोपेतां रक्ष्याम्यः सुकृती पठेत्। सदीर्घायु सुखी पुत्री बलवान् बुद्धिमान् भवेत्। प्रणम्य श्री गणेशं च श्रीरामं मारुतिं तथा रक्षामि मां पठेत् प्राज्ञः श्रद्धा भक्ति समन्वितः। शिरो मे हनुमान् पातु भालं पवननन्दनः। आञ्जनेयो दृशो पातु रामचन्द्र प्रियश्रुति। घ्राणं पातु महावीरो मुखं लक्ष्मण प्राणदः। जिह्वां मनोजवः पातु कण्ठं पातु जितेन्द्रियः। स्कन्धो महाबली पातु भुजो सङ्कटमोचनः। करो विशम्भरः पातु हृदयं सर्वशक्तिमान्। मध्यं पातु महातेजः नाभिं सागरलग्नकः। रामदूतं कटी पातु शक्तिनी राक्षसेन्द्रजित्। उरुपुच्छ बलः पातु भीमगर्वापहारकः। जानुनी श्रीपदः पातु जङ्गे लङ्काप्रदाहकः।
पादो श्रीरामभक्तस्य सूर्यमण्डलभक्षकः हनुमान् पातु मे कायं मकरध्वजन्मदः एतां रुद्रबलोपेतां रक्ष्याम्यः सुकृती पठेत् स दीर्घायु सुखी पुत्री बलवान् बुद्धिमान् भवेत्। प्रणम्य श्रीगणेशं च श्रीरामं मारुतिं तथा रक्ष्यामीमां पठेत् प्राज्ञः श्रद्धा भक्ति समन्वितः शिरो मे हनुमान् पातु भालं पवननन्दनः आञ्जनेयो दृशो पातु रामचन्द्र प्रियश्रुति घ्राणं पातु महावीरो मुखं लक्ष्मण प्राणदः जिह्वां मनोजवः पातु कंठं पातु जितेन्द्रियः स्कन्धो महाबली पातु भुजो संकटमोचनः करो विशंभरः पातु हृदयं सर्वशक्तिमान् मध्यं पातु महातेजः नाभिं सागरलग्नकः रामदूतं कटी पातु शक्तिनी राक्षसेन्द्रजित् पुरुपुच्छ बलः पातु भीमगर्वापहारकः जानुनी श्रीपदः पातु जङ्गे लङ्काप्रदाहकः पादो श्रीरामभक्तस्य सूर्यमण्डलभक्षकः हनुमान् पातु मे कायं मकरध्वजन्मदः एतां रुद्रबलोपेतां रक्ष्याम्यः सुकृती पठेत् स दीर्घायु सुखी पुत्री बलवान् बुद्धिमान् भवेत्। प्रणम्य श्रीगणेशं च श्रीरामं मारुतिं तथा रक्ष्यामीमां पठेत् प्राज्ञः श्रद्धा भक्ति समन्वितः शिरो मे हनुमान् पातु भालं पवननन्दनः आञ्जनेयो दृशो पातु रामचन्द्र प्रियश्रुति घ्राणं पातु महावीरो मुखं लक्ष्मण प्राणदः जिह्वां मनोजवः पातु कंठं पातु जितेन्द्रियः स्कन्धो महाबली पातु भुजो संकटमोचनः करो विशंभरः पातु हृदयं सर्वशक्तिमान् मध्यं पातु महातेजः नाभिं सागरलग्नकः रामदूतं कटी पातु शक्तिनी राक्षसेन्द्रजित् पुरुपुच्छ बलः पातु भीमगर्वापहारकः जानुनी श्रीपदः पातु जङ्गे लङ्काप्रदाहकः पादो श्रीरामभक्तस्य सूर्यमण्डलभक्षकः हनुमान् पातु मे कायं मकरध्वजन्मदः एतां रुद्रबलोपेतां रक्ष्याम्यः सुकृती पठेत् स दीर्घायु सुखी पुत्री बलवान् बुद्धिमान् भवेत्। प्रणम्य श्रीगणेशं च श्रीरामं मारुतिं तथा रक्ष्यामीमां पठेत् प्राज्ञः श्रद्धा भक्ति समन्वितः शिरो मे हनुमान् पातु भालं पवननन्दनः आञ्जनेयो दृशो पातु रामचन्द्र प्रियश्रुति घ्राणं पातु महावीरो मुखं लक्ष्मण प्राणदः जिह्वां मनोजवः पातु कंठं पातु जितेन्द्रियः स्कन्धो महाबली पातु भुजो संकटमोचनः करो विशंभरः पातु हृदयं सर्वशक्तिमान् मध्यं पातु महातेजः नाभिं सागरलग्नकः रामदूतं कटी पातु शक्तिनी राक्षसेन्द्रजित् पुरुपुच्छ बलः पातु भीमगर्वापहारकः जानुनी श्रीपदः पातु जङ्गे लङ्काप्रदाहकः पादो श्रीरामभक्तस्य सूर्यमण्डलभक्षकः हनुमान् पातु मे कायं मकरध्वजन्मदः एतां रुद्रबलोपेतां रक्ष्याम्यः सुकृती पठेत् स दीर्घायु सुखी पुत्री बलवान् बुद्धिमान् भवेत्। प्रणम्य श्रीगणेशं च श्रीरामं मारुतिं तथा रक्ष्यामीमां पठेत् प्राज्ञः श्रद्धा भक्ति समन्वितः शिरो मे हनुमान् पातु भालं पवननन्दनः आञ्जनेयो दृशो पातु रामचन्द्र प्रियश्रुति घ्राणं पातु महावीरो मुखं लक्ष्मण प्राणदः जिह्वां मनोजवः पातु कंठं पातु जितेन्द्रियः स्कन्धो महाबली पातु भुजो संकटमोचनः करो विशंभरः पातु हृदयं सर्वशक्तिमान् मध्यं पातु महातेजः नाभिं सागरलग्नकः
रामदूतं कटी पातु शक्तिनी राक्षसेन्द्रजित् उरुपुच्छ बलः पातु भीमगर्वापहारकः जानुनी श्रीपदः पातु जङ्गे लङ्काप्रदाहकः पादो श्रीरामभक्तस्य सूर्यमण्डलभक्षकः हनुमान् पातु मे कायं मकरध्वजन्मदः एतां रुद्रबलोपेतां रक्ष्याम्यः सुकृती पठेत् सदीर्घायु सुखी पुत्री बलवान् बुद्धिमान् भवेत्। प्रणम्य श्रीगणेशं च श्रीरामं मारुतिं तथा रक्ष्यामीमां पठेत् प्राज्ञः श्रद्धा भक्ति समन्वितः शिरो मे हनुमान् पातु भालं पवननन्दनः आञ्जनेयो दृशो पातु रामचन्द्र प्रियश्रुति घ्राणं पातु महावीरो मुखं लक्ष्मण प्राणदः जिह्वां मनोजवः पातु कण्ठं पातु जितेन्द्रियः स्कन्धो महाबली पातु भुजो सङ्कटमोचनः करो विशम्भरः पातु हृदयं सर्वशक्तिमान् मध्यं पातु महातेजः नाभिं सागरलग्नकः रामदूतं कटी पातु शक्तिनी राक्षसेन्द्रजित् उरुपुच्छ बलः पातु भीमगर्वापहारकः जानुनी श्रीपदः पातु जङ्गे लङ्काप्रदाहकः पादो श्रीरामभक्तस्य सूर्यमण्डलभक्षकः हनुमान् पातु मे कायं मकरध्वजन्मदः एतां रुद्रबलोपेतां रक्ष्याम्यः सुकृती पठेत् सदीर्घायु सुखी पुत्री बलवान् बुद्धिमान् भवेत्। प्रणम्य श्रीगणेशं च श्रीरामं मारुतिं तथा रक्ष्यामीमां पठेत् प्राज्ञः श्रद्धा भक्ति समन्वितः शिरो मे हनुमान् पातु भालं पवननन्दनः आञ्जनेयो दृशो पातु रामचन्द्र प्रियश्रुति घ्राणं पातु महावीरो मुखं लक्ष्मण प्राणदः जिह्वां मनोजवः पातु कण्ठं पातु जितेन्द्रियः स्कन्धो महाबली पातु भुजो सङ्कटमोचनः करो विशम्भरः पातु हृदयं सर्वशक्तिमान् मध्यं पातु महातेजः नाभिं सागरलग्नकः रामदूतं कटी पातु शक्तिनी राक्षसेन्द्रजित् उरुपुच्छ बलः पातु भीमगर्वापहारकः जानुनी श्रीपदः पातु जङ्गे लङ्काप्रदाहकः पादो श्रीरामभक्तस्य सूर्यमण्डलभक्षकः हनुमान् पातु मे कायं मकरध्वजन्मदः एतां रुद्रबलोपेतां रक्ष्याम्यः सुकृती पठेत् सदीर्घायु सुखी पुत्री बलवान् बुद्धिमान् भवेत्। प्रणम्य श्रीगणेशं च श्रीरामं मारुतिं तथा रक्ष्यामीमां पठेत् प्राज्ञः श्रद्धा भक्ति समन्वितः शिरो मे हनुमान् पातु भालं पवननन्दनः आञ्जनेयो दृशो पातु रामचन्द्र प्रियश्रुति घ्राणं पातु महावीरो मुखं लक्ष्मण प्राणदः जिह्वां मनोजवः पातु कण्ठं पातु जितेन्द्रियः स्कन्धो महाबली पातु भुजो सङ्कटमोचनः करो विशम्भरः पातु हृदयं सर्वशक्तिमान् मध्यं पातु महातेजः नाभिं सागरलग्नकः रामदूतं कटी पातु शक्तिनी राक्षसेन्द्रजित् उरुपुच्छ बलः पातु भीमगर्वापहारकः जानुनी श्रीपदः पातु जङ्गे लङ्काप्रदाहकः पादो श्रीरामभक्तस्य सूर्यमण्डलभक्षकः हनुमान् पातु मे कायं मकरध्वजन्मदः एतां रुद्रबलोपेतां रक्ष्याम्यः सुकृती पठेत् सदीर्घायु सुखी पुत्री बलवान् बुद्धिमान् भवेत्। प्रणम्य श्रीगणेशं च श्रीरामं मारुतिं तथा रक्ष्यामीमां पठेत् प्राज्ञः श्रद्धा भक्ति समन्वितः शिरो मे हनुमान् पातु भालं पवननन्दनः आञ्जनेयो दृशो पातु रामचन्द्र प्रियश्रुति घ्राणं पातु महावीरो मुखं लक्ष्मण प्राणदः जिह्वां मनोजवः पातु कण्ठं पातु जितेन्द्रियः
स्कन्धो महाबली पातु भुजो सङ्कटमोचनः करो विशम्भरः पातु हृदयं सर्वशक्तिमान् मध्यं पातु महातेजः नाभिं सागरलग्नकः रामदूतं कटी पातु शक्तिनी राक्षसेन्द्रजित् उरुपुच्छ बलः पातु भीमगर्वापहारकः जानुनी श्रीपदः पातु जङ्गे लङ्काप्रदाहकः पादो श्रीरामभक्तस्य सूर्यमण्डलभक्षकः हनुमान् पातु मे कायं मकरध्वजन्मदः एतां रुद्रबलोपेतां रक्ष्याम्यः सुकृती पठेत् सदीर्घायु सुखी पुत्री बलवान् बुद्धिमान् भवेत् इति श्री हनुमद्रक्षास्तोत्रम् श्री हनुमतार्पणमस्तु। ओम हनुमते नमः।